मङ्गलस्तोत्रम् मङ्गलं मुकरामाय रघुरामाय मङ्गलम् मङ्गलं पद्मवक्त्राय रामभद्राय मङ्गलम् मङ्गलं कौशलेन्द्राय रामचन्द्राय मङ्गलम् मङ्गलं ममनाथाय रघुनाथाय मङ्गलम् मङ्गलं रणधीराय रघुवीराय मङ्गलम् मङ्गलं सत्यसन्धाय राजसिंहाय मङ्गलम् मङ्गलं निरवध्याय वेदवेद्याय मङ्गलम् मङ्गलं मुक्तिमूलाय मेघनीलाय मङ्गलम् मङ्गलं सत्वरध्वस्तरुद्रचापाय मङ्गलम् मङ्गलं जानकीनेत्रपूर्णपात्राय मङ्गलम् मङ्गलं मिथिलानाथमौलिरत्नाय मङ्गलम् मङ्गलं निस्सपत्नाय मङ्गलं नीलशालिने मङ्गलं मैथिलीधन्यवनवासाय मङ्गलम् मङ्गलं लक्ष्मणोपात्तभृत्यकृत्याय मङ्गलम् मङ्गलं गुहसङ्गेन गङ्गाकूलनिवासिने मङ्गलं गौतमीतीरपारिजाताय मङ्गलम् मङ्गलं दण्डकारण्यवासिनिर्वाच्येतसे मङ्गलं शबरीदत्तफलमूलाभिलाषिणे मङ्गलं सद्गुणारोपचापहस्ताय मङ्गलम् मङ्गलं वायुपुत्रेण वन्दनीयाय मङ्गलम् मङ्गलं वालिसुग्रीवहर्षशोकाभिघातिने मङ्गलं मैथिलीमौलिमणिरञ्जितवक्षसे मङ्गलं सर्वलोकानां शरण्याय मह्यसे मङ्गलं सागरोत्साहशृङ्गभङ्गविधायिने मङ्गलं वासवामित्रमर्दनोवृत्तबाहवे मङ्गलं विश्वमित्राय विद्रावणदयादृशे मङ्गलं वीक्षमाणाय मैथिलीवदनाम्बुजम् मङ्गलं विनिवृत्ताय पुरं पौरनिवृत्तये मङ्गलं भरतप्रीतिप्राप्तराजाय मङ्गलम् मङ्गलं मैथिलीयोगमहनीयाय मङ्गलम् मङ्गलं हारकोटिरपादपीठाय मङ्गलम् मङ्गलं रणधुर्याय तुङ्गपन्नगशायिने मङ्गलं सह्यजामात्यसान्निध्यकृतचेतसे मङ्गलं मानुषे लोके वैकुण्ठमिति तिष्ठते शेषशैलनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलं वेधसो वेदिमेदिनि ग्रहमेधिने वरदाय दयाधाम्ने वीरोदाराय मङ्गलम् मङ्गलं धनदादान दत्तशक्तिषि सम्पदे मङ्गलं नारसिंहाय नरसिंहाय मङ्गलम् मङ्गलं मामहिनीला नित्यमुक्तैकचक्षुषे यैदं कीर्तयन् नित्यं मङ्गलं मङ्गलस्तवं वर्तयेत् पुरतस्तस्य मङ्गलाय तन्नं हरि इति श्रीरघुनाथमङ्गलं सम्पूर्णम्।